श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं द्वाविंशः सर्गः कनिष्ठेनापि सुग्रीवेण स्वापकारं क्षमयन् वाली ताराबुद्धिं प्रशंसन् सुग्रीवं तारावचनमानने प्रेरयन् अङ्गदपालनं रामकार्यकरणं च सम्प्रार्थ्य स्वकण्ठात् उत्तार्य काञ्चनमालां सुग्रीवकण्ठे विनिवेश्य अङ्गदं प्रति हिममुपदेशतो वालिनः प्राण उदकामन् वालिनोद्भुता पदानं प्रशंसन्तः कपिगणा बहुशः पर्यदेवयन् सम्प्राप्त नववियोग दुःखार्था तारा वालिनं परिरभ्यापतत् वीक्षमानस्तु समन्तासुः सर्वतो मन्दमुच्छ्वसन् आदावेव तु सुग्रीवं ददर्शानुजमग्रतः तं प्राप्त विजयं वाली सुग्रीवं प्लवगेश्वरम् आभाष्य व्यक्तया वाचा स्नेहमिदमब्रवीत् सुग्रीवदोषेण न मां गन्तुमर्हसि किल्बिषान् कृष्यमाणं भविष्येव बुद्धिर्मोहेण मां बलात् युगपद्धि विहितं तात न मन्ये सुखमावयोः सौहार्दं भ्रातृयुक्तं हि तदिदं जातमन्यथा प्रतिपद्य त्वमद्यैव राज्यमेषां वनौकसां मामप्यद्यैव गच्छन्तं विद्धि वैवस्वतक्षयं जीवितं च हि राजं च श्रियं च विपुलां तथा प्रजाहां येष वै तूर्णम् अहम् चाहार्हितं यशः अस्यां त्वहमवस्थायां वीरवक्ष्यामि यद्वचः यद्यप्ययुत्सुकरं राजन् कर्तुमेव त्वमर्हसि श्रुवार्हं सुखसंवृद्धं बालमेनं मम बालिशम् बाष्पपूर्णमुखं पश्य भूमौ पतितमङ्गदम् मम प्राणैः प्रियतरं पुत्रं पुत्र विमौ पुत्रं पुत्रमिवौ वौरसं मया हि मम हीनार्थं सर्वतः परिपालय त्वमप्यस्य पिता दाता परित्राता च सर्वशः भयेष्व भयद्वश्चैव यथाहं प्लवगेश्वर एष तारात्मज श्रीमान् त्वया तुल्यपराक्रमः रक्षसां च वदे तेषाम् अग्रतस्ते भविष्यति अनुरूपाणि कर्माणि विक्रम्य बलवान्द्रने करिष्यत्येष तारेयस्तेजस्वी तरुणोद्गतः सुषेण दुहितो दुहिता चेयम् अर्थसूक्ष्म विनिश्चये औत्पातिके च विविधे सर्वतः परिनिष्ठिता यदेषा साधिष्वति ब्रूयात् कार्यं तन्मुक्तं संशयम् नहिता रामतं किञ्चिदन्यता परिवर्तते राघवस्य च ते कार्यं कर्तव्यम् अविशङ्कया स्याद्धर्मोद्याह्यकरुण हकरणे त्वां च हिंसादपमानितः इमां च मालामादस्त्व दिव्यां सुग्रीव काञ्चनीम् उदारा श्रीस्थिता ह्यस्यां सम्प्रजह्यान्मृते मयि इत्येवमुक्तः सुग्रीवो वालिना भ्रातृसौहृतात् हर्षं त्यक्त्वा पुनर्दीनो ग्रहह्रस्य इवोडुराट् तद्वालिवचनाच्छान्तः कुर्वन्युक्तमतन्द्रितः जग्राहसोऽभ्यभनुज्ञातो मालां तां चैव काञ्चनीं तां मालां काञ्चनीं दत्त्वां दृष्ट्वा चैवात्मजं स्थितं संसिद्धप्रेत्यमाभावाय स्नेहादङ्गदमब्रवीत् देशकालौ भजत्वाद्य क्षममानः प्रिया प्रिये सुखदुःखसह काले सुग्रीववशगो भव यथा हि त्वं महाबाहो लालितः
सततं मया न तथा वर्तमानं त्वां सुग्रीवो बहुमन्यते नास्यामि मित्रैर्गतं गच्छेर् मा शत्रुभिरिन्दम भर्तुरर्थ परो दान्तः सुग्रीववशगो भव न चाति प्रणयः कार्यः कर्तव्यो प्रणयश्च ते उभयं हि महादोषं तस्मादन्तरद्रुग्भव इत्युक्त्वा त विवृत्ताक्षः शरसंपीडितो भृशं विवृतैर्दशनैर्भीमै बभूवोत्कान्तजीवितः ततो विचुक्रुषुस्तत्र वानराः ययूतपाः परिदेवयमानास्ते सर्वे प्लवगसत्तमाः किष्किन्धा ह्यद्य शून्या च स्वर्गते वानरेश्वरे उद्यानानि च शून्यानि पर्वताः खाननानि च हते प्लवगशार्दूले निष्प्रभा वानराः कृताः यस्य वेगेन महता खाननानि वनानि च पुष्पैर्गेणानु बध्यन्ते करिष्यति तद्यतः कः येन दत्तं महद्युद्धं गन्धर्वस्य महात्मनः गोलभस्य महाबाहोर्दश वर्षाणि पञ्च च नैव रात्रौ न दिवसे तद्युद्धुमुप शाम्यति ततः षोडशमे वर्षे गोलभो विनिपातितः तं हत्वा दुर्विनीतं तु वाली दंश्राकरालवान् सर्वभयङ्करास्माकं कथमेष निपातितः अते तु वीरे प्लवगातिपे तदा वने चरास्तत्र न शर्मलेभिरे वनेचरा सिंहयुते महावने यता हि गावो निहते गवां पतो ततस्तु तारान्यवसानर्न वप्लुता मृतस्य भर्तुर्वदनं समाश्रिता जगाम भूमिं परिरश्म्य वालिनं महाद्रुमं छिन्नमिवाश्रिता लता इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे द्वाविंशः सर्गः।